ओम अपानाय स्वाहा, ओम व्यानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा, ओम ब्रह्मणे नमः। मध्ये नैवेद्यं समर्पयामि। अग्निदेवताभ्यो नमो नमः। सर्वदाः जनार्थे यजमानस्याः सर्वरक्षितानां देवताः श्रद्धाभक्तिपूर्वके अग्निदेवताः तेजबलः विद्यां बुद्धिं धनम आयुष्यम आरोग्यम भव्यमे मम इति सर्वानां वर्णो उत्सवांग भूतं शीघ्रमेव पूर्णाहुति वर्णोत्सवेन फलप्रसादेन मम वर्णोत्सव सद्गुरु साईनाथ अग्निदेवता स्वभयां गुरुब्रह्मादिपिताः फलप्रसाद सर्वजनाः गोत्रं गोत्राभिवृद्धिरस्तु कर्माङ्गदेवताः सद्गुरु साईनाथ देवता फलप्रसाद सिद्धिरस्तु वरुणराज देवता फलप्रसाद सिद्धिरस्तु सर्वदेवता फलप्रसाद सिद्धिरस्तु तथास्तु परिपूर्णमस्तु तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे देवी स्वस्तिर्नः स्वस्तिर्माध्येभ्यः पूर्वं दिगानुभेषं शन्नो स्तुतिपदे शन्येष्पदे ॐ शान्ति शान्ति शान्तिः सुखिनो
గుడి 100 सद्गुरु श्री क्षेत्र श्री साईनाथ देवता धर्म सद्गुरु गुरु दत्तात्रेय स्वामी देवता धर्म आदित्यादि नवग्रह देवता धर्म सर्वे तस्याः गणेशर्मः ब्राह्मण विद्याभक्ति समेत्याः इष्टिदानि मंत्रस्याः सर्वनिवाणां सर्वनिवाराणां यजमानस्याः विरगोत्रभवस्याः मल्लिकार्जुनशर्मः यजमानस्य रतानाम्य भक्ति समेत्याः सहकुटुम्ब सहपरिवारस्य श्रीवत्सगोत्रभवस्य आनन्दशर्मः यजमानस्य संगीतावती समेतस्य पवन शर्मः पुत्रस्य सहकुटुम्ब सहपरिवारस्याः यजमानस्याः आनंद शर्मा यजमानस्याः धर्मस्य सर्वपत्नी समेतस्याः सहकुटुम्बानां सहपरिवाराणां यावलोकभवस्याः सर्वचन्द्रजनां यस्याः मंजुलाधर्मपत्नी समेतस्याः श्रीनिवासनी यजमानस्याः करुणाधर्मपत्नी समेतस्याः सहकुटुम्ब सहपरिवारस्याः पुण्यगोत्रभवस्याः मंजुलजनां यस्याः अर्चनाधर्मपत्नी समेतस्याः सहकुटुम्ब सहपरिवारस्याः विनकुलगोत्रभवस्याः सत्यनारायण शर्मा यजमानस्याः अनुजाधर्मपत्नी समेतस्याः बाबुराव शर्मा यजमानस्याः अपराधमुक्तिनयस्याः सहकुटुम्बस्यां सर्वैवास्यां वस्त्रिगोत्रभवस्याः धैर्य अभय विजय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं सकल आरिष्ट ग्रहाणां पीडा निवारणं मम शारीरिक मानसिक आरोग्यिक पीडा निवारणं मम गृहे चिरकाल सुख शांति धनधान्यादि संपत्ति संतति फल प्रदानेन सांवत्सरिके आषाढ़ मासः सद्गुरु शिरडी क्षेत्रे साईनाथ देवता गुरु पूर्णिमा पर्व काले मम नगरः देवता देवालयः आद्य दिने श्रद्धा भक्ति पूर्वके सद्गुरु साईनाथ देवता अष्टो उपचार अभिषेकेन सहित अलंकृत्यम् अष्टोत्तर नामावली सह पूजां करिष्ये। तत्रावरुद्धः महागणपति स्मरणे विनियोगः पुष्पम् बड़े लाल हो जाते
अपवित्रं पवित्रो वा सर्वाङ्गस्थायतो विवाह यस्परे पुण्डरीकाक्षो सहायाभ्यन्तर्गते पूजाद्रव्याणि सम्प्रोक्ष यजमानस्यात्मानि च सम्प्रोक्ष अपवित्रं पवित्रो वा सर्वाङ्गस्थायतो विवाह यस्मरे पुण्डरीकाक्षो सभायाभ्यन्तर्गते सर्वायजमानस्याः शरीरपवित्राणाम् आत्मपवित्राणां देवाः सर्वाः पवित्राणां पत्न्यो देवानां सर्वदा कामना सिद्ध्यर्थं शुचिवो हव्यामृतस्वतिं वसानां शुचिरगातं धातां शुचिरा वसन्तो देवानां कृतभृतयोः कामना सिद्ध्यर्थं पवित्राणां मध्याद गुरो साईनां देवताभ्यो नमो नमः पदयोः पाद्यम् शालिग्रामे कारज्य सिन्धो सैतपुत्रो पादपुत्राय समाधिरूपाय पदपाद्यं हस्ताभिराजनीयं जयशिस्नाम सद्गुरु साईनाथ महाराज की जय। साईनाथ देवालय नमः पादयोः पद्मं समर्पयामि अंतयोः समर्पयामि मुखे आसनं समर्पयामि शिरसा स्नानं समर्पयामि सद्गुरु साईनाथ देवालय नमः। ओम गंधं समर्पयामि गुरु साईनाथ देवालय नमः। अभिषेकाते गंधं भाई निकालना
मंदिर में हो? हाँ क्या? शिवा सर्व्याय तवतया नारधर्मया याते रुद्रा शिवा तमाघोरावकाशिनी तया नस्तनवा संतमया गजन्ता विनागरी यामिदं गिरजन्तास्ते विभत्सस्तवे शिवा गिरजतां गुरुमाहिकं श्रीप्रसन्नगद शिवेन दास्वा गिरिशाक्षा धामति यदा सर्वमेक्षणं स्मरादुल विश्वाभूतानि सदुष्टं प्रयान्तिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेघसे अथोजसत्त्वानो अन्तेभ्यो नमः प्रमञ्चधत्वनस्तमभयोराज्ञयोध्या यत्निरहितपरागो भगवो वपान् अवतत्तगुं सहस्राक्षिदेशिने निषेधशल्या नमः शिवोदमेभ्यः प्रदाने भ्यतवो नमो नमो आयित्यभ्यः नमो नमो तेभ्यः नमो नमो आसीनेभ्यः शेयनेभ्यः नमो नमो सभभ्यताभ्यः नमो नमो शिक्षभ्यताभ्यः नमो नमो सभाभ्यः नमो नमो स्वेभ्यः नमो नमः समाव्याजनेभ्यः विद्यतेभ्यः नमो नमो गणाभ्यः सुमुखतीभ्यः नमो नमो कुशेभ्यः वृषभतेभ्यः नमो नमो राधेभ्यः राधवेभ्यः नमो नमो गणेभ्यः गणपतिभ्यः नमो नमो विदुपेभ्यः विश्वरूपेभ्यः नमो नमो महाभ्यः शिलगेभ्यः नमो नमो हृदेभ्यः हृदपतिभ्यः नमो हृदेभ्यः हृदपतिभ्यः नमो सेनाभ्यः सेनाभ्यः नमो शत्रुभ्यः नमो कृत्यभ्यः दगालेभ्यः नमो बलालेभ्यः कामालेभ्यः नमो पुंलिकेभ्यः निषादेभ्यः नमो शुक्रभ्यः नमो प्रभृभ्यः शरभ्यः नमो सभाभ्यः सभापतिभ्यः नमो नमः नमो भवाय च रुद्राय च नमः सर्वाय प्रकृते नमो नीलग्रीवाय श्रीगंधाय नमः कपत्रे तविट्टवेदाय नमः साधुनाचार्य सततन्वने नमो गिरिजाय पवित्राय नमो मेघतमाय ललेश्वरे नमो हस्वाय बालाय नमो भगवते भगवती अते नमः बुद्धाय नमः स्वरे नमः क्रियात्मकाय नमः आसवेदा शिलाय नमः शीघ्राय लधेभ्याय नमो ऊर्म्याय नमस्पत्याय लोकत्याय लधेभ्याय नमो तीर्थाय कनिष्ठाय नमो पूर्वजाय नमः मध्यमाय जगल्भ्याय नमो जगन्याय बुद्ध्याय नमो सौभ्याय वदन्त्याय नमो नमः सौभ्याय वदन्त्याय नमो याज्ञाय क्षेम्याय पर्वत्याय कल्याय नमो श्रोत्याय आवन्याय नमो मन्याय कक्षाय नमो समाय नमो आसुसीनाय साधुराय नमः शूराय नमः
नमो वर्मणे नमो धूपने नमो भीमने नमो भूताय दुर्देनाय नमो दुर्दभ्याय हन्याय नमो दुर्गाय नमो धूताय राजनेहिने नमो तीक्ष्णे वेदस्वाय राजदूतने नमो सूर्याय नमस्याय नमो कात्याय दानीभ्याय नमो सत्याय दानाध्याय वैशत्याय नमो नमो मत्स्याय नमो मेघाय विभुत्याय नमो ईत्याय नमो पांचाय नमो वासुदेवाय वास्तुवाय हर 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 नमः सोमाय गरुडाय नमो स्थापराय नारायण मंगाय विभुतित मुद्राय भीमाय अग्रेवाय धूदेवाय नमो अग्रे दानीय नमो केवच हरि केवलधाराय नमः संभवे नमो भवे नमः शिखराय महेश्वराय नमः शिवाय हेमधराय नमः दीप्याय पूज्याय नमः पार्याय वार्याय वक्रताय लोकताय नमः आचार्याय तालाध्याय नमः शिष्याय वेदाय प्रभायाय नमः यज्ञाय प्रवद्याय नमो मीक्षराय केनाय कपटने नमो द्रोष्टाय गुरुवाय नमो सर्वाय गणपतेय सुदेशाय नमो पापभ्याय नमो रजत्याय नमो दुर्गाय हत्याय लोभ्याय